गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षुर्यजत्राः स्थिरैरव्यष्टुष्टुवासतनूभिः व्यसेम देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्ता असि त्वमेव केवलं धर्ता असि त्वमेव केवलं हर्ता असि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मा असि नित्यं ऋतं वच्मि सत्यं वच्मि अवतं माम अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवनुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्रातात् अवधरातात् सर्वतो मां पाहि पाहि सामन्तात्। त्वं वाङ्मयः त्वं चिन्मयः त्वम् आनन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं ततो जायते सर्वं जगदिदं तत्त्व तिष्ठति सर्वं जगदिदं त्रैलयमेष्यति सर्वं जगदिदं त्रैप्रत्येति त्वं भूमिरापो अनिलो अनिलो नभः त्वं चत्वारि भक्तपदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं वायुः त्वं वायुः त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मभूर्भुवः स्वरोम गणादीदं पूर्वमुच्चार्य गणादीदं तदन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणरुद्धम् एततव मनुस्वरूपं गकार पूर्वरूपम् अकार मध्यरूपम् अनुस्वार शान्त्यरूपं बिन्दुः उत्तररूपम् नादः सन्तानं सहिता सन्धिः शेषा गणेश विद्या गणऋषिः विजृत गायत्री छन्द गणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विघ्नमहे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशम् अंकुशधारिणि रथं च वरदं हस्ते विरामणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलेपनाङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो।